चंद्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। चंद्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। चंद्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। चंद्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। चंद्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। चंद्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। चंद्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। चंद्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। चंद्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। चंद्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। चंद्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। चंद्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। चंद्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। चंद्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। चंद्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। चंद्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। चंद्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे। चंद्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे।
चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर्लक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर्लक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर्लक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर्लक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर्लक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर्लक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर्लक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर्लक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर्लक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर्लक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर्लक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर्लक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर्लक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर्लक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर्लक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर्लक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर्लक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभसां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर्लक्ष्मीर्नश्यतां त्वां वृणे
चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे
प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां
प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां
प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टं मुदारां तां पद्मिनीं शरणमहं प्रपद्येर् अलक्ष्मीर्नश्यतां त्वां वृणे